पुनः अत इञ् इञ् प्रत्यये किं भवति माण्डूकी अपि रूपं भवति। एवं मण्डूकशब्दात् कानि कानि रूपाणि भवन्ति? माण्डूकेयः, माण्डूकः, माण्डूकिः इति रूपम्। एवं रूपत्रयं तत्र। अनन्तरम् अग्रे बहूनि सूत्राणि सन्ति भो। एतानि सूत्राणि वयं बहुवारं पठितवन्तः, इदानीं श्रुतवन्तः, श्रुतपूर्वाणि सूत्राणि। तत्र स्त्रीभ्यो ठक् इति सूत्रं, स्त्रीभ्यो ठक् इति अग्रिमं सूत्रम्। एतत् सूत्रमपि वयं बहुवारं दृष्टवन्तः, श्रुतवन्तः च। स्त्रीभ्यो ठक् इति सूत्रं भवति। तत्र पश्यतु, स्त्रीभ्यो ठक् इत्यत्र सामान्यं सूत्रं। तत्र किमस्ति? स्त्री प्रत्ययान्तेभ्यः ठक् स्यात् इत्यर्थः। स्त्री प्रत्ययान्तशब्दाः, यत्र स्त्री प्रत्ययान्तशब्दाः भवन्ति तत्र किं भवति? तत्र ठक् प्रत्ययः स्यात् इत्यर्थः। ठक् प्रत्ययः स्यात्। तर्हि तत्र किं भवति? स्त्रीभ्यो ठक् इत्यत्र उदाहरणं सिद्धमस्ति। एतत् वयं पूर्वमपि दृष्टवन्तः इति कृत्वा अहम् अग्रे गच्छामि। स्त्री प्रत्ययान्तशब्देभ्यः यदा आपन्तशब्दाः, ञन्तशब्दाः, तादृशेभ्यः उगति एतेभ्यः किं भवति? स्त्री प्रत्ययान्तेभ्यः इति। स्त्री शब्देन टापादयः स्त्री प्रत्ययाः चातुर्थिकाः गृह्यन्ते। अन्य स्त्री प्रत्ययान्तेभ्यः इति अर्थः स्वीकरणीयः। अत्र उदाहरणं तत्र वैनतेयः इति उदाहरणं। वैनतेयः, विनतायाः अपत्यम् इत्यर्थे वैनतेयः गरुडः। विनता नाम गरुडस्य माता। विनता गरुडमाता तत्र अस्ति। विनता नाम गरुडमाता तस्याः अपत्यम् इत्यर्थे वैनतेयः इति रूपम्। विनता ठक् प्रत्ययस्य आयने इति सूत्रेण एय। तर्हि विनता एय आदिवृद्धि, वैनता एय यस्येति च इति अकारलोपः। वैनत् एय, वैनतेय इति भवति। वैनतेय, वैनतेयः इति रूपं भवति। वैनतेयः। बाह्वादित्वाद् सौमित्रिः इति। बाह्वादित्वाद् सौमित्री। बाह्वादिगणे पठितः अस्ति सुमित्रा इति शब्दः। सुमित्रा इति शब्दः अस्ति। सुमित्रा इति शब्दः वस्तुतः आपन्तशब्दः, स्त्रीलिङ्गशब्दः, स्त्री प्रत्ययान्तः। तर्हि ठक् भवितुम् अर्हति, परन्तु न भवति। किमर्थं न भवति इत्युक्ते तत्र सः शब्दः गणे पठितः। कस्मिन् गणे? बाह्वादिगणे पठितः। तेन कारणेन बाह्वादिगणे पठितः इति कारणेन तत्र किं भवति? तस्मात् शब्दात् किम् अण् प्रत्ययः भवति। क्षम्यताम्, इञ् प्रत्ययः भवति। बाह्वादिभ्यः इति सूत्रेण इञ् प्रत्ययः भवति। तेन सौमित्रिः इति उदाहरणं। सुमित्रायाः अपत्यम् इत्युक्ते लक्ष्मणः। सौमित्रिः, सौमित्रिः। सुमित्रा इति शब्दः, सुमित्रा शब्दात् इञ् प्रत्ययः आदिवृद्धि, सौमित्र इ यस्येति च इति अकारलोपः। सौमित्र इ, सौमित्री। सापत्नः इत्यपि शब्दमस्ति। सपत्न्याः अपत्यम्। सपत्नी इति यदा यदा सपत्नी इति यदा यदा दशरथस्य
तिस्रः पत्न्यः तर्हि सा एका कौसल्या अस्ति अपरा कैकेयी अस्ति तर्हि एका सपत्नी अस्ति सपत्नी इति वदति तद् तर्हि सपत्न्याः अपत्यम् इत्यर्थे किं भवति सपत्नी शब्दः शिवादिगणे पठितः शिवादिगणे अस्ति इति कृत्वा अण् प्रत्ययः भवति अस्तिङीबन्ध शब्दः स्त्री प्रत्ययान्तः शब्दः परन्तु तद् गणे पठितः इति तर्हि अत्र स्त्रीभ्यो ठक् इति सूत्रं बाधित्वा तत्र किं भवति अण् प्रत्ययः भवति तर्हि सपत्नी अण् सापत्नी आदिवृद्धि सापत्नी अण् यस्य च इति इकारलोपः सापत्न सापत्न तस्य सुप्रत्ययरुत्वे विसर्गे सापत्नः इति रूपं भवति सापत्नः तर्हि एतद्द्वयं प्रत्युदाहरणं दत्तं तदेतदर्थं दर्शितं यत्र गणे भवति चेत् ठक् प्रत्ययस्य बाधा भवति इति आशयः ठक् प्रत्ययं बाधित्वा तत्र एवं भवति इति एतत् सूत्रं सम्पन्नम् अग्रिमं सूत्रं द्व्यचः द्व्यचः इति सूत्रम् द्व्यचः द्व्यचः स्त्री प्रत्ययान्तात् अपत्ये ठक् प्रत्ययः भवति इति अस्ति किमस्ति पश्यतु द्व्यचः स्त्री प्रत्ययान्तात् अर्थात् अच् द्वय द्व्यचः इति द्व्यचः इत्युक्ते कः अर्थः द्व्यचः इत्युक्ते अच् द्वय युक्त इत्यर्थः स्त्रीभ्यो ठक् इति सूत्रात् ठक् इति अनुवर्तते तर्हि प्रश्नः एषः पश्यतु यत्र वर्ण स्वरद्वयम् अनन्तरं स्त्री प्रत्ययान्तः भवति इति चिन्तयतु द्व्यचः स्त्री प्रत्ययान्तात् अपत्ये ठक् परन्तु अत्र प्रश्नः अस्ति स्त्री प्रत्ययान्तात् ठक् तु भवन्तः पूर्वमेव उक्तवन्तः तद् द्व्यचः वा भवतु त्रिस्वरः वा भवतु तत्र तथा नियमः नास्ति स्त्रीभ्यो ठक् इति सूत्रे वर्णनियमः नास्ति अच्छ एकं भवति चेत् वा द्वयं भवति चेत् वा त्रयं भवति वा इति तर्हि स्त्रीभ्यो ठक् इति सूत्रेणैव ठक् प्रत्ययः भवति पुनः अनेन सूत्रेण किमर्थं विशेषवचनं किमर्थम् इति तर्हि वदति तस्य आशयः भिन्नः द्व्यचः इति सूत्रस्य आवश्यकता नाम तन्नामिका अणो अपवादः इति अवृद्धाभ्य नदी मानुषी इति सूत्रेण तत्र मानुषी नाम यत्र भवति तत्र अण् प्रत्ययः विहितः अस्ति पूर्वमेव तस्य तं बाधितुं तस्य अपवादरूपेण एतत् सूत्रम् तत्र पूर्वोक्त किम् अवृद्धाभ्यो नदी मानुषीभ्यस्तन्नामिकाभ्यः इति सूत्रेण तत्र मानुषी नाम अस्ति इति कृत्वा मानुषी नाम अस्ति यत्र तत्र दत्ता इति शब्दः दत्ता इति यदि दत्ता इति शब्दः मानुषी नाम अस्ति चेत् अनन्तरं द्व्यचति अस्ति मानुषी नाम अस्ति चेत् तत्र अवृद्धाभ्यो इति नदी मानुषीभ्यः तन्नामिकाभ्यः इति सूत्रेण तत्र किं भवितुमर्हति तत्र अण् प्रत्ययः भवितुमर्हति पूर्वसूत्रं तं बाधित्वा तस्य अपवादः एषः एतत् सूत्रम् अर्थात् अवृद्धाभ्यो इति सूत्रस्य अणः बाधार्थम् एतत् सूत्रं किमस्ति तन्नामिकाणो अपवादः विशेषसूत्रं तेन कारणेन कृतम् अन्यथा ठक् प्रत्ययः तु स्त्रीभ्यो ठक् इति सूत्रेणैव प्राप्नोति
परन्तु स्त्रीभ्यो ढक् इति सूत्रेणैव प्राप्ते पुनः किमर्थम् इदं सूत्रम् इति चेत् स्त्रीभ्यो ढक् इति सूत्रेण यः ढक् प्रत्ययः भवति तस्य ढक् प्रत्ययस्य तन्नामिकाणो इति सूत्रे अणः तस्य बाधा भवति। तर्हि तादृश अणः अपवादः अस्ति इदं सूत्रम्। सो पहले ढक् तस्य अणा बाधा अण प्रत्ययेन तस्य पुनः बाधायै अपवादरूपेण इदं सूत्रं ढक्। दात्तेयः इति उदाहरणं। दात्तेयः दत्तायाः अपत्यम्। दत्तायाः अपत्यम् इत्यर्थे ढक् प्रत्ययः। दत्तायाः अपत्यम् इत्यर्थे दत्तायाः अपत्यम् इत्यर्थे दत्ता शब्दः ढक् प्रत्ययः ये आदेशः किति च इति सूत्रेण आदिवृद्धि दात्त एय किति च ढक् अस्ति खलु एय दात्त एय यस्यति च इति अकारलोपः दात्त एय दात्तेय सुप्रत्यये विसर्गे दात्तेयः इति रूपम्। तर्हि कथं पार्थः इति प्रश्नः। पार्थः इति कथम् अभवत्? तत्रापि द्व्यच् अस्ति खलु। पृथा इति अस्ति कुन्ती। पृथा नाम कुन्ती। पृथायाः अपत्यं पार्थः। पृथायाः अपत्यं पार्थः। पार्थो अर्जुनः। तर्हि तत्रापि द्व्यच् अस्ति खलु। द्व्यच् अस्ति चेत् पार्थेय इति भवितव्यम्। परन्तु पार्थः इति दृश्यते। तर्हि तत् कथम् इति प्रश्नः। पार्थशब्दः भिन्नमस्ति। पार्थशब्दः तस्य इदम् इति सूत्रेण अस्ति। शिवादिगणे पठितः शब्दः शिवादित्वात् अपत्य एव अनित्य अन्ये केचन वदन्ति। केचन वदन्ति तत्र केषाञ्चन मतमस्ति तत्र ननु पृथायाः अपत्यं पार्थ इति कथं तन्नामिकाणं बाधित्वा द्वचः इति ढक् प्रसङ्गादित्यतः कैसे कथं पृथायाः अपत्यं पार्थ इति कथं द्वचः इति ढक् भवितुमर्हति खलु इति प्रश्नः। उत्तरं शिवादित्वाद् अपत्य एव अण् इत्यन्ये केषाञ्चन आचार्याणां मतं तद् किमस्ति शिवादिगणे पठितशब्दः इति कृत्वा अण् तेन पार्थः इति एकं मतं। तस्य इदम् इत्यपि अर्थे अण् प्रत्ययः भवति तस्य इदम् इति सूत्रेण इत्यपि एकः पक्षः अस्ति। पक्षद्वयं तत्र अस्ति। तस्य इदम् इत्यपि अस्ति परन्तु तदपेक्षया शिवादित्वाद् अण् योग्यं भासते। एवम् इतश्च एवम् अग्रे गच्छामः। अग्रिमं सूत्रम् एतत् सूत्रमपि वयं श्रुतवन्तः। श्रुतपूर्वसूत्रम् इदानीं किञ्चित् कालात् पूर्वमपि अहम् उक्तवान्। इतश्चानिञः अहम् आदौ एव उक्तवान् यानि सूत्राणि मया सूचितानि पूर्वं तानि सर्वाणि सूत्राणि अग्रे अग्रे भवन्ति इति। तर्हि इदानीं स्त्रीभ्यो ढक् अभवत् द्वचः अभवत् एतत् सर्वं भवति अग्रे। इतश्चानिञः इति सूत्रम्। इतश्च इतः च अनिञः द्वचः इति अनुवर्तते ढक् इति अनुवर्तते तस्यापत्यं तद्धिताः अन्य सर्वं समानम्। इतः इत्युक्ते इकारान्तात् इत्यर्थः पञ्चमी। इतः इति पञ्चमी इकारान्तात्। द्वचः यदि विशेषनियमः इकारान्तशब्दः यदि द्वच् भवति तर्हि ततः अपत्ये अर्थे ठक् स्यात्। न तु इञन्तात् इति। यदि इञन्तशब्दः भवति चेत् ततः न भवति। इञन्तात् न भवति। न तु इञन्तात्
इकारान्त शब्दः भवेत्। इकारान्त द्व्यचः अपत्ये ठक् स्यात् न तु इञन्तात् इति, न तु इञन्तात्, इञन्तात् इति शब्दात् न भवति। तत्र तर्हि अत्र ऋष्यन्धक वृष्णिकुरुभ्यश्च इति सूत्रेण विहितस्य अणः बाधा अस्ति। अत्र बाधकमस्ति एतत् सूत्रम्। अत्र तत्र आगत तस्मिन् गणे एते सर्वे ऋषिवाचकाः शब्दाः। के सन्ति तत्र? के शब्दाः सन्ति? दौलेयः, दुली नाम ऋषिः, पुनः नैधेयः, निधि नाम ऋषिः, पुनः आत्रेयः, अत्रि नाम ऋषिः। एवम् अत्रिः प्रसिद्धः आत्रेय इति। अर्थात् अत्र सर्वे ऋषिवाचकशब्दाः। तर्हि ऋषिवाचकशब्दाः भवन्ति चेत् ऋष्यन्धक वृष्णिकुरुभ्यश्च इति सूत्रेण अण् प्रत्ययः भवति। तर्हि तं बाधित्वा अत्र इकारान्तात् द्व्यचः अपत्ये ठक् स्यात् इति ठक् प्रत्ययः विधीयते। तर्हि ऋष्यन्तक वृष्णिकुरुभ्यश्च इति सूत्रस्य अपवादसूत्रम् अस्ति, अणः अपवादः। तर्हि पश्यतु प्रक्रियां। दुलेः अपत्यं, दुलेः अपत्यं, दुली नाम ऋषिः, दुलेः अपत्यं किं भवति? दौलेयः, ठक् प्रत्ययः, ए आदेशः, किति च इति आदिवृद्धि, दु इति दौ भवति, दौला एय अकारलोपे दौलेय, सुप्रत्यय दौलेयः। एवं निधेः अपत्यं नैधेयः, निधेः अपत्यं नैधेयः, निधेः अपत्यं नैधेयः। निधि ठक् एय आदिवृद्धि, नैध एय, नैध एय नैधेयः इति भवति। अत्रि अस्ति चेत् आत्रेयः। अत्र सिद्धान्तकौमुद्याम् उपरि नास्ति, मनोरमायाम् अत्रेयः इत्यपि उदाहरणं दत्तमस्ति। अत्रिः प्रसिद्धः परत्वात् अयं ऋष्यणमपि बाधते इति भावः इति। अग्रिमं सूत्रं शुभ्रादिभ्यश्च, शुभ्रादिभ्यश्च इति सूत्रं। शुभ्रादिभ्यश्च एतत् सूत्रमपि अस्माभिः पूर्वं श्रुतं, पूर्वं सूत्रं शुभ्रादिगणः। गणपाठं पश्यतु अनन्तरं। शुभ्रादिगणे पठितशब्देभ्यः ठक् प्रत्ययः भवति। शुभ्रादिगणपठितशब्देभ्यः कः प्रत्ययः भवति? ठक्, ठक् प्रत्ययः भवति। प्रक्रिया कथं भवति? शुभ्र ठ कित् अस्ति आदिवृद्धि, शौभ्र एय शौभ्रेय, शौभ्रेय शुभ्रादिगणः। बहवः शब्दाः सन्ति तस्मिन् गणे। शुभ्र विष्ट पुर ब्रह्मकृत शतद्वार शलाधल शलागाभ्रु, बहवः शब्दाः सन्ति। तद् पुनः अनन्तरं तेन कारणेन अनन्तरं पश्यतु। बहवः शब्दाः तस्मिन् गणे सन्ति। तर्हि वयम् अग्रे गच्छामः। विकर्णकुशीतक, विकर्णकुशीतकात् काश्यपे, विकीर्णकुशीतकात् काश्यपे, काश्यपे गोत्रे, काश्यपे गोत्रे विकर्ण कुशीतकयोः अपत्यमित्यर्थे ठक् प्रत्ययः भवति। स्पष्टमस्ति सूत्रार्थः किमस्ति? विकर्णशब्दः कुशीतकशब्दः, विकर्णशब्दः कुशीतकः शब्दः ठक् इति अनुवर्तते। ठक् प्रत्ययविधायकं सूत्रं
तर्हि कश्यपगोत्रे जातः काश्यप इति अस्ति चेत् काश्यपः विकर्णः तस्य अपत्यं वैकर्णेयः कश्यपगोत्रे जातः विकर्णः काश्यपः विकर्णः तस्य अपत्यं वैकर्णेयः पुनः कश्यपगोत्रे जातः कुशीतकः तस्य गोत्रं कौशीतकेयः प्रक्रिया तो स्पष्टा अस्ति भो ठक् प्रत्ययः एय आदेशः आदिवृद्धि किति च आदिवृद्धि वैकर्णेयः विकर्ण आदिवृद्धि भवति वैकर्ण एय वैकर्णेय कौशीतकी कुशीतक आदिवृद्धि कौ कौ कौशीतकी कौशीतकी कौशीतकः कौशीतकः तस्य अपत्यमस्ति कौशीतकस्य कुशीतकस्य अपत्यं कुशीतकस्य अपत्यं कुशीतकस्य अपत्यम् इति कौशीतकः अग्रे यदि यदि सः कश्यपः नास्ति यदि सः कश्यपः नास्ति तर्हि किं भवति कौशी तर्हि किं भवति तस्य रूपं वैकर्णिः अतइञ् भवति यदि सः कश्यपगोत्रे नास्ति विकर्णः कश्यपगोत्रात् भिन्नः विकर्णः है न विकर्णः कश्यपगोत्रे एव भवति इति नास्ति तर्हि अन्यस्मिन् गोत्रे कश्चित् विकर्णः अस्ति चेत् तस्य अपत्यं वैकर्णिः अत इञ् इति इञ् प्रत्ययः भवति वैकर्णिः एवं कश्यपगोत्रे नास्ति अपरः कुशीतकः तर्हि तस्य अपत्यं कौशीतकिः अत इञ् कश्यपगोत्रे अस्ति चेत् वैकर्णेयः कौशीतकयः काश्यपगोत्रे नास्ति चेत् वैकर्णिः कौशीतकिः ध्रुवः मुक्च अरे इदानीं वयम् अत्र तिष्ठामः समयः जातः एतद् रेकार्डिङ्ग् समाप्तम्